नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं श्रीमद्भागवतमहापुराणस्य विषये आलोचनां करिष्यामः। श्रीमद्भागवतमहापुराणं व्यासदेवः एव रचयत्। नारदीय पुराणानुसारं पंचमं महापुराणं श्रीमद्भागवतमहापुराणं भवति। श्रीमद्भागवतमहापुराणम् आत्मानम् अष्टमपुराणम् इति आमनति। श्रीमद्भागवतमहापुराणं नारायणस्य उरुद्वयाङ्गस्वरूपं भवति। परीक्षितशुकसंवादः श्रीमद्भागवतमहापुराणे अस्ति। श्रीमद्भागवतमहापुराणस्य प्रतिपाद्यविषयः भवति श्रीकृष्णस्य लीलागुणयशो वर्णनम्। श्रीमद्भागवतमहापुराणे 12 स्कन्धाः सन्ति। श्रीमद्भागवतमहापुराणे 335 अध्यायाः सन्ति। श्रीमद्भागवतमहापुराणे 18,000 श्लोकाः सन्ति। इत्युक्ते 18,000 श्लोकाः वर्तन्ते। श्रीमद्भागवतमहापुराणे प्रथमस्कन्धे 19 अध्यायाः वर्तन्ते। श्रीमद्भागवतमहापुराणे द्वितीयस्कन्धे 10 अध्यायाः सन्ति। श्रीमद्भागवतमहापुराणे तृतीयस्कन्धे 33 अध्यायाः सन्ति। श्रीमद्भागवतमहापुराणे चतुर्थस्कन्धे 31 अध्यायाः वर्तन्ते। श्रीमद्भागवतमहापुराणे पंचमस्कन्धे 26 अध्यायाः विद्यन्ते। श्रीमद्भागवतमहापुराणे षष्ठस्कन्धे 19 अध्यायाः सन्ति। श्रीमद्भागवतमहापुराणे सप्तमस्कन्धे 15 अध्यायाः विद्यन्ते। श्रीमद्भागवतमहापुराणे अष्टमस्कन्धे 24 अध्यायाः सन्ति। श्रीमद्भागवतमहापुराणे नवमस्कन्धे 24 अध्यायाः सन्ति। श्रीमद्भागवतमहापुराणे दशमस्कन्धे 90 अध्यायाः विद्यन्ते। श्रीमद्भागवतमहापुराणे एकादशस्कन्धे 31 अध्यायाः वर्तन्ते। श्रीमद्भागवतमहापुराणे 12स्कन्धे 13 अध्यायाः सन्ति। श्रीमद्भागवतमहापुराणस्य 12स्कन्धमाहत्य 335 अध्यायाः विद्यन्ते। श्रीमद्भागवतमहापुराणे 12 स्कन्धेषु दशमस्कन्धः अत्यन्तं विशालः भवति। श्रीमद्भागवतमहापुराणस्य 12 स्कन्धेषु द्वितीयस्कन्धः लघुस्कन्धः भवति। श्रीमद्भागवतमहापुराणं साक्षात् भगवतः श्रीकृष्णस्य वाङ्मय
मूर्ति स्वरूपम अस्ति। श्रीमद् भागवत महापुराणस्य 12 स्कन्धाः भगवतः श्रीकृष्णस्य साक्षात् अवयवस्वरूपाः भवन्ति। अवयवस्वरूपाः इत्युक्ते शरीरस्वरूपाः भवन्ति अथवा शरीरस्य अंगविशेषाः भवन्ति। शूतशौनक संवादः श्रीमद्भागवत महापुराणे प्रथम स्कन्धे विद्यते। व्यास नारद प्रश्नोत्तरं श्रीमद्भागवत महापुराणे प्रथम स्कन्धे अस्ति। पांडवचरितं श्रीमद्भागवत महापुराणे प्रथम स्कन्धे आलोचितम्। शृंगी द्वारा परीक्षित ब्रह्मशापः श्रीमद्भागवत महापुराणे प्रथम स्कन्धे विद्यते। परीक्षित प्रश्नः श्रीमद्भागवत महापुराणे प्रथम स्कन्धे आलोचितः। ब्रह्म नारद संवादः श्रीमद्भागवत महापुराणे द्वितीय स्कन्धे आलोचितः। चतुश्लोकी भागवतोपदेशः श्रीमद्भागवत महापुराणे द्वितीय स्कन्धे उक्तः। पुराण लक्षणं श्रीमद्भागवत महापुराणे द्वितीय स्कन्धे कथितम्। विदुर उद्धव संवादः श्रीमद्भागवत महापुराणे तृतीय स्कन्धे भणितः। विदुर मैत्रेय वार्तालापः श्रीमद्भागवत महापुराणे तृतीय स्कन्धे आलोचितः। वराहकृत पृथिवी उद्धारः श्रीमद्भागवत महापुराणे तृतीय स्कन्धे उदितः। हिरण्याक्ष वधः श्रीमद्भागवत महापुराणे तृतीय स्कन्धे आलोचितः। मनु शतरूपोत्पत्तिः श्रीमद्भागवत महापुराणे तृतीय स्कन्धे उक्ता। इत्युक्ते वैवस्वत मनुः यः आसीत् तस्य मनोः पत्नी आसीत् शतरूपा। अतः वैवस्वत शतरूपयोः उत्पत्तिः श्रीमद्भागवत महापुराणे तृतीय स्कन्धे एव कथिता अस्ति। वैवस्वत मनोः पत्न्याः नाम शतरूपा आसीत्। कर्दम देवहूति विवाहः श्रीमद्भागवत महापुराणे तृतीय स्कन्धे कथितः। कर्दमस्य पत्नी देवहूति आसीत्। कपिलावतारः श्रीमद्भागवत महापुराणे तृतीय स्कन्धे भणितः। कपिलस्य सांख्यतत्त्वोपदेशः श्रीमद्भागवत महापुराणे तृतीय स्कन्धे दत्तः अस्ति। सतीचरितं श्रीमद्भागवत महापुराणे चतुर्थ स्कन्धे उक्तम्। दक्षयज्ञ विध्वंसः श्रीमद्भागवत महापुराणे चतुर्थ स्कन्धे अस्ति। ध्रुव वेन पृथ्वीनां चरित्रं श्रीमद्भागवत महापुराणे चतुर्थ स्कन्धे प्रोक्तम्। पुरञ्जनोपाख्यानं श्रीमद्भागवत महापुराणे चतुर्थ स्कन्धे कथितम्। प्रियव्रतोपाख्यानं श्रीमद्भागवत महापुराणे पंचम स्कन्धे कथितम्।
नाभि ऋषभचरितम् श्रीमद्भागवत महापुराणे पंचम स्कंधे कथितम्। भरत हूण संवादः श्रीमद्भागवत महापुराणे पंचम स्कंधे कथितः। भवाटवी वर्णनम् श्रीमद्भागवत महापुराणे पंचम स्कंधे आलोचितम्। भूगोल खगोल नरक वर्णनम् श्रीमद्भागवत महापुराणे पंचम स्कंधे आलोचितम्। सर्वेषु पापिराजेषु अजामिलः अत्यन्तं पापिराजः आसीत्। अजामिलोपाख्यानं श्रीमद्भागवत महापुराणे षष्ठ स्कंधे विवृतम्। वृत्रासुरं वृत्रः नाम इंद्र अमारयत्। वृत्रासुरवध प्रसंगः श्रीमद्भागवत महापुराणे षष्ठ स्कंधे आलोचितः। चित्रकेतुपाख्यानं श्रीमद्भागवत महापुराणे षष्ठ स्कंधे कथितम्। मरुदुत्पत्तिः श्रीमद्भागवत महापुराणे षष्ठ स्कंधे कथिता। नारद युधिष्ठिर संवादः श्रीमद्भागवत महापुराणे सप्तम स्कंधे कथितः। प्रहल्लाद चरितम् श्रीमद्भागवत महापुराणे सप्तम स्कंधे आलोचितम्। नारद पुनर्जन्म वृत्तान्तः श्रीमद्भागवत महापुराणे सप्तम स्कंधे आलोचितः। चतुर्दश मन्वंतर वर्णनम् श्रीमद्भागवत महापुराणे अष्टम स्कंधे कथितम्। गजेन्द्रमोक्षः श्रीमद्भागवत महापुराणे अष्टम स्कंधे प्रकटितः। समुद्रमंथनं श्रीमद्भागवत महापुराणे अष्टम स्कंधे आलोचितम्। बलिवामनयोश्चरितम् श्रीमद्भागवत महापुराणे अष्टम स्कंधे आलोचितम्। मत्स्यावतार कथा श्रीमद्भागवत महापुराणे अष्टम स्कंधे इरीता इत्युक्ते कथिता। शुद्युम्न चरितम् श्रीमद्भागवत महापुराणे नवम स्कंधे उक्तम्। सुकन्या चरितम् श्रीमद्भागवत महापुराणे नवम स्कंधे चर्चितम्। अम्बरीषोपाख्यानं श्रीमद्भागवत महापुराणे नवम स्कंधे समचर्चितम्। इक्ष्वाकुवंशवर्णनम् इत्युक्ते सूर्यवंशवर्णनम् श्रीमद्भागवत महापुराणे नवम स्कंधे उक्तम्। काकुत्स्थवंशवर्णनम् श्रीमद्भागवत महापुराणे नवम स्कंधे आलोचितम्। खट्वांग मान्धाता सौभारी त्रिशंकु शगर भगीरथ रामादीनां चरित्रम् श्रीमद्भागवत महापुराणे नवम स्कंधे आलोचितम्। परशुराम चरितम् श्रीमद्भागवत महापुराणे नवम स्कंधे अभिहितम् इत्युक्ते कथितम्। श्रीकृष्ण चरितम् श्रीमद्भागवत महापुराणे
दशमस्कन्धे आलोचितम्। पूतनावधः श्रीमद्भागवत महापुराणे दशमस्कन्धे आलोचितः। रासलीला श्रीमद्भागवत महापुराणे दशमस्कन्धे आलोचिता। कंस जरासंध युद्धम श्रीमद्भागवत महापुराणे दशमस्कन्धे अस्ति। चीरहरणम इत्युक्ते वस्त्रहरणम श्रीमद्भागवत महापुराणे दशमस्कन्धे विद्यते। गोवर्धन पर्वत धारणम श्रीमद्भागवत महापुराणे दशमस्कन्धे विवेचितम्। कालयवनवधः श्रीमद्भागवत महापुराणे दशमस्कन्धे उक्तः। रुक्मिणी हरण द्वारिका निर्माणं च श्रीमद्भागवत महापुराणे दशमस्कन्धे कथिते स्तः। श्यमन्तकमण्युपाख्यानं श्रीमद्भागवत महापुराणे दशमस्कन्धे उदितम् इत्युक्ते कथितम्। बाणासुर युद्धम श्रीमद्भागवत महापुराणे दशमस्कन्धे उक्तम्। भीमासुरवधः श्रीमद्भागवत महापुराणे दशमस्कन्धे कथितः। सुदामाचरितं श्रीमद्भागवत महापुराणे दशमस्कन्धे प्रोक्तम्। वेदस्तुतिवर्णनं श्रीमद्भागवत महापुराणे दशमस्कन्धे कृतम्। श्रीकृष्णोद्धव संवादः श्रीमद्भागवत महापुराणे एकादशस्कन्धे अस्ति। भागवत धर्म निरूपणं श्रीमद्भागवत महापुराणे एकादशस्कन्धे विहितम्। यदुकुलनाशः श्रीमद्भागवत महापुराणे एकादशस्कन्धे आलोचितः। कलियुग राजवंशवर्णनं श्रीमद्भागवत महापुराणे दशमस्कन्धे अस्ति। परीक्षिन्मोक्षः इत्युक्ते परीक्षितः मोक्षः श्रीमद्भागवत महापुराणे द्वादशस्कन्धे आलोचितः। वेदशाखा विभाजनं श्रीमद्भागवत महापुराणे द्वादशस्कन्धे कृतम्। मार्कण्डेय मुनिचरितं श्रीमद्भागवत महापुराणे द्वादशस्कन्धे अस्ति। इत्युक्ते यथा मार्कण्डेय मुनिचरितं मार्कण्डेय पुराणे आलोचितं तथैव मार्कण्डेय मुनिचरितं अस्मिन्नेव श्रीमद्भागवत पुराणेपि आलोचितं वर्तते द्वादशस्कन्धे। सूर्यव्यूह पुराण संख्या वर्णनं च श्रीमद्भागवत महापुराणे द्वादशस्कन्धे कथिते स्तः। श्रीमद्भागवत महापुराणस्य निगूढ़ तत्वेषु मुख्ये तत्वे साध्य साधने च भवतः। श्रीमद्भागवत महापुराणानुसारं ब्रह्मा विष्णु महेश्वरादयः गुणावताराः भवन्ति। श्रीमद्भागवत महापुराणे त्रीणि साधनानि भवन्ति यथा कर्म ज्ञान योग इति
इमानि। श्रीमद्भागवत महापुराणे त्रिविध साधनेषु मुख्यं साधनं भवति भक्तिः। रासपञ्चाध्यायी श्रीमद्भागवत महापुराणे अस्ति। रासपञ्चाध्यायी श्रीमद्भागवत महापुराणे दशमस्कन्धे वर्तते। श्रीमद्भागवत महापुराणस्य रचना तमिळदेशे अभवत्। विद्यावतां परीक्षा श्रीमद्भागवत महापुराणे एव क्रियते, अतः अयं श्लोकः उच्यते। रणांगणे शस्त्रभृतां परीक्षा, विपत्तिकाले गृहिणी परीक्षा, आखेटकालेऽर्जुनस्य परीक्षा, विद्यावतां भागवते परीक्षा। व्यासदेवः श्रान्तः सन् अन्तिमे इदं श्रीमद्भागवत महापुराणम् अरचयत् इति केचित् पौराणिकाः अपि आमनन्ति। अद्य श्रीमद्भागवत महापुराणस्य विषये वयम् आलोचनां कृतवन्तः। श्वः लिङ्गमहापुराणस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।